ग्रस्तादव उत्तरात्तादव दक्षिणात्तादव चोर्ध्वात्तादव आधरात्ताद सर्वतो मां पाहि पाहि समन्दात् त्वं वाङ्मय त्वं चिन्मय त्वं वाङ्मय त्वं चिन्मयः त्वमानन्दमय त्वं ब्रह्ममय सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयैदमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिराप नलो नभः त्वं चत्वारि वाक्पदानि त्वं गणत्रयातीतः त्वं देशत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः मयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिपूर्वच्चार्य वर्णादीन् तदनन्तरमनुस्वारः परतरः अर्धेन्द्रसितं तारेण रुद्धम् एतत्त्वम् अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारचान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सुखिदासन्धिः कैशाग्नेश विद्या गणकऋषि निश्रुतगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय